हरिः ओम् नमः सर्वेभ्यः। भाषापाकः द्वितीयः इत्यस्य अद्य पञ्चदशः पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। तद्धितप्रकरणस्य अध्ययनं प्रचलत् अस्ति। अग्रे सरामः। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः दशाधिकशततमः पाठः अष्टाध्याय्यां विद्यमानस्य कस्यचन सूत्रस्य विषये तेन सूत्रेण सिद्धानां शब्दानां विषये किञ्चित् प्रतिपादयति। तत्र पञ्चमाध्यायस्य तृतीये पादे विद्यमानम् इदं सूत्रं दीर्घं सूत्रम् अस्ति। वदामि। सद्यः परुत्परारैषमः परेद्यव्यद्य पूर्वेद्युरन्येद्युरन्यतरेद्युरपरेद्युरधरेद्युरभयेद्युरुत्तरेद्युः इति सूत्रं। वस्तुतः अस्मिन् सूत्रे किमपि नास्ति। आहत्य 14 तद्धितान्तशब्दाः अत्र अस्मिन् सूत्रे क्रमेण पाठिताः वर्तन्ते। सद्यः प्रभृतयः शब्दाः निपात्यन्ते इति अत्र काशिकायाम् उल्लेखः। निपात्यन्ते इत्युक्ते प्रकृतिः प्रत्ययः तत्र प्रक्रियायां किमपि आदेशरूपकं कार्यं भवति कस्मिन् अर्थे प्रत्ययाः विधीयन्ते एतत् सर्वम् अत्र निपातनात् एव लभ्यते। के एते 14 शब्दाः? सद्यः, परुत्, परारि, ऐषमः, परेद्यवि, परेद्यवि अस्ति, अद्य, पूर्वेद्युः, अन्येद्युः, अन्यतरेद्युः, इतरेद्युः, अपरेद्युः, अधरेद्युः, उभयेद्युः, उत्तरेद्युः एते सर्वे शब्दाः अत्र निपात्यन्ते इति अत्र निर्देशः। भवतां पुस्तके विद्यमाने लेखे अस्मात् सूत्रात् एव बहवः शब्दाः तेषां प्रकृतिः प्रत्ययः अर्थः इति सर्वं तत्र दत्तम् अस्ति। अतः अत्र मया तस्य संकलनं कृतं। तत्र विद्यमानः प्रथमः शब्दः सद्यः इति। समान इति शब्दात् द्यस् इति प्रत्यये कृते सद्यः इति शब्दः सिद्ध्यति। समान शब्दस्य स इति परिवर्तनं भवति। एतत् सर्वं निपातनेनैव स्वीकर्तव्यं। समाने अहनि ऑन द सेम डे ऑन द करंट डे इति अर्थः। परुत् इति द्वितीयः शब्दः पूर्व इति शब्दात् उत् प्रत्यये कृते सिद्ध्यति। पूर्व शब्दस्य पर इति परिवर्तनं भवति। पूर्वस्मिन् संवत्सरे इन द प्रीवियस ईयर इति अर्थः। परारी इति तादृशः एव शब्दः पूर्वतर इत्यस्मात् शब्दात् आरि इति प्रत्यये कृते अयं शब्दः सिद्ध्यति। पूर्वतर शब्दस्य पर इति परिवर्तनम् आदेशः तत्र आरि इति क्रियते चेत् परारि इति भवति। पूर्वतरं संवत्सरं तस्मिन्, सो इन द ईयर बिफोर द प्रीवियस ईयर। ऐषमः इदम् इत्यस्मात् शब्दात् समसण प्रत्यये कृते इदम् इत्यस्य इष् भावे कृते आदिवृद्धिं कृत्वा ऐषम इति शब्दः सिद्ध्यति। अस्मिन् संवत्सरे इति अत्र आशयः। परेद्यवि इति कश्चन विशेषः शब्दः परेद्यवि इति। पर इति शब्दात् एद्यवि इति प्रत्यये कृते परस्मिन् अहनि on the other day, on a different day, on a next day इत्यस्मिन् अर्थे अयं शब्दः सिद्ध्यति। अत्र पुस्तके अयं निर्देशः अपि वर्तते। परेद्युः इति शब्दः अनुचितः। बहुभिः छात्रैः भाषायां परेद्युः इति शब्दः प्रयुज्यते। तत्र कः विशेषः इति चेत् मुग्धबोधव्याकरणम् इति किञ्चन अन्यत् व्याकरणमस्ति। तस्मिन् व्याकरणे अस्य शब्दस्य साधुत्वं वर्तते इति निर्देशः शब्दकल्पद्रुमे कृतः अस्ति। अतः शब्दकल्पद्रुमे किमुच्यते? परेद्युः इति शब्दः पर इत्यस्मात् शब्दात् एद्युस् इति प्रत्यये कृते सिद्ध्यति। परन्तु पाणिनिना अस्मिन् सन्दर्भे किमपि न उक्तं, वार्तिककारेण किमपि न उक्तं, भाष्यकारेण किमपि न उक्तम्। अतः
त्रयं यत्र प्रमाणरूपेण स्वीक्रियते तस्मिन् व्याकरणे अस्य शब्दस्य साधुत्वं वक्तुं न शक्यते। अतः पाणिनीयव्याकरणेन अयं शब्दः असाधु एव स्वीकर्तव्यः इति अत्र आशयः। अग्रे अद्य इति अस्ति। इदम् इत्यस्मात् शब्दात् द्य इति प्रत्ययः विधीयते। अस्मिन् अहनि टुडे इति अत्र आशयः इति अत्र अर्थः सिद्ध्यति। तदनन्तरम् अद्य इत्यस्मात् अनन्तरं पूर्वे द्युः, अन्ये द्युः, अन्यतरे द्युः, इतरे द्युः इत्येतेषु सर्वेषु अपि शब्देषु एद्युस् इति समानः प्रत्ययः तत्र टेबल मध्ये सर्वं निर्दिष्टमस्ति। पूर्वे द्युः, अन्ये द्युः, अन्यतरे द्युः, इतरे द्युः, अपरे द्युः, अधरे द्युः, उभये द्युः, उत्तरे द्युः सर्वेषाम् अर्थाः अपि अत्र लिखिताः वर्तन्ते। एतेषु सर्वेषु विद्यमानः एद्युस् प्रत्ययः यद्यपि निपातनेन भवति तथापि तत्र वार्तिककारेण वार्तिकमपि एकं पाठितं वर्तते। तस्य वार्तिकस्य भिन्नेषु स्वरूपेषु निर्देशः काशिकायां भिन्नरूपेण, कौमुद्यां भिन्नरूपेण निर्देशः कृतः दृश्यते। पूर्वान्यान्यतरे तरा पराधरो भयोत्तरेभ्यो अहनि इत्युक्ते दिनस्य निर्देशार्थम् एद्युस् इति प्रत्ययः भवति। नो चेत् कौमुद्यां पूर्वादिभ्यः अष्टभ्यः अहनि एद्युस् इति वार्तिकं तत्र पाठितं वर्तते। अनेन प्रकारेण अत्र अस्मिन् सूत्रे चतुर्दशानां शब्दानां निपातनेन साधुत्वम् उक्तमस्ति। एते सर्वेपि शब्दाः अव्ययसंज्ञकाः सन्ति। अतः एतेषां यथा लिखितं तथैव प्रयोगः करणीयः। तत्र विभक्तिप्रत्ययाः नैव प्रयोक्तव्याः। अतः सद्ये दिने, नो चेत् ऐषमे वर्षे, नो चेत् पूर्वे द्यौ, यथा साधुः इत्यस्य साधुः भवति तथैव पूर्वे द्युः इत्यस्य पूर्वे द्यौ इति किमपि न करणीयम्। अपि च एतेषु सर्वेषु शब्देषु विद्यमानः विसर्गः तत्र शब्दे एव मूलरूपेण विद्यते। तत्र प्रथमैकवचनस्य विसर्गः नास्ति। पूर्वे द्यु इति शब्दः नास्ति, पूर्वे द्युः इति विसर्गसहितः एव तत्र शब्दः। तदेव अव्ययसंज्ञकम् इति अत्र ज्ञातव्यम्। अनेन प्रकारेण अस्मिन् लेखे आहत्य चतुर्दशानां शब्दानां व्युत्पत्तिः इत्युक्ते कः प्रकृतिः, कः प्रत्ययः, अपि च कः अर्थः इति सर्वं चिन्तितम्, उक्तं, निर्दिष्टं, स्पष्टीकृतं वर्तते। अत्रैव भवतां पुस्तके विद्यमानस्य 10+100तमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 12+100तमः पाठः तः इत्यनेन येषाम् अन्तः भवति तादृशानां शब्दानां विषये किञ्चित् स्पष्टीकरोति। तत्र तः इति स्वरूपकः तद्धितप्रत्ययः तसिल् इति पञ्चमाध्यायस्य तृतीयपादस्य सप्तमेन सूत्रेण दीयते। तथा च तसि इति पञ्चमाध्यायस्य चतुर्थपादस्य 45th सूत्रेण दीयते। अतः तत्र तः इत्यत्र कः प्रत्ययः इति चेत् कुत्रचित् तत्र तसिल् इति प्रत्ययः भवितुम् अर्हति, कुत्रचित् अन्यत्र तत्र तसि इति प्रत्ययः भवितुम् अर्हति। पश्यामः। तसिल् इति प्रत्ययः कुत्र भवति इति चेत् तत्र पञ्चम्यास्तसिल् इति सूत्रम्। अनेन सूत्रेण बहुभ्यः सर्वनामसंज्ञकेभ्यः शब्देभ्यः, सर्वेभ्यः न बहुभ्यः, मोस्ट ऑफ द सर्वनाम वर्ड्स, बहुभ्यः सर्वनामसंज्ञकशब्देभ्यः पञ्चम्यर्थे, पञ्चमी विभक्त्याः अर्थे तसिल् इति प्रत्ययः भवति। सर्वेभ्यः इत्यस्मिन् अर्थे सर्वतः इति शब्दः, विश्वेभ्यः इत्यस्मिन् अर्थे विश्वतः इति शब्दः, बहु प्रचलिताः शब्दाः। तेषामेव अत्र व्युत्पत्तिः अर्थविधानं च कृतमस्ति। उभयतः, एकतः, बहुतः, ततः, यतः, अतः एते सर्वेपि शब्दाः यत्र यत्र सर्वनामसदृशशब्दस्य अन्ते तः इति दृश्यते, श्रूयते
तत्र पञ्चम्यास्तसिल् इति सूत्रेण तसिल् इति प्रत्ययः अस्ति। लकारस्य इत्संज्ञा लोपः भवति, इकारः उच्चारणार्थः तस्य लोपः भवति, तस्य सकारस्य विसर्गे कृते तः इति अन्ते श्रूयते। अस्माभिः तु भाषायां गृहतः, शालातः, विद्यालयतः एतादृशः अपि शब्दाः प्रयुक्ताः दृश्यन्ते। तेषां विषये तसि इति प्रत्ययः अस्ति। पंचमाध्यायस्य चतुर्थे पादे विद्यमानमिदं सूत्रम् अपादाने चाहीयरुहोः इति सूत्रेण सर्वेभ्यः अपि प्रातिपदिकेभ्यः अपादाने अर्थे सूक्ष्मः भेदः अस्ति। पूर्वम् उक्तं पञ्चम्यर्थे, इदानीम् उच्यते अपादाने अर्थे। सामान्यरूपेण मुख्यतः सरलः एव अर्थः, परन्तु अपादाने अर्थे इत्यत्र कारकस्य अर्थे इति निर्देशः अस्ति, पञ्चम्यर्थे इत्यत्र तु विभक्तेः अर्थे इति निर्देशः अस्ति। तर्हि सर्वेभ्यः अपि प्रातिपदिकेभ्यः अपादाने अर्थे तसि इति प्रत्ययः भवति। यथा गृहात्, पुनरेकवारम् अपादाने अर्थे लिविंग फ्रॉम द हाउस, तत्र गृहतः गच्छामि, शालातः, नदीतः, वृक्षतः, साधुतः, देवालयतः, and so on. So in the introductory spoken Sanskrit classes, when we don't teach all the vibhaktis, this is a typical way to teach how to use the apadana karakam. Tatra taha मूलरूपेण तसि इति प्रत्ययः इकारस्य उच्चारणार्थं स्थापनं कृतमस्ति, अतः तस्य लोपः भवति। तस् इत्यत्र सकारस्य विसर्गे कृते तः इति तत्र सर्वत्र अन्ते श्रूयते। इदानीं यद्यपि अत्र अपादाने अर्थे तसि प्रत्ययः उक्तः अस्ति, तथापि तत्र कौमुद्यां किञ्चन वार्तिकं श्रूयते, नो चेत् किञ्चन वाक्यं कश्चन विशेषः निर्दिष्टः अस्ति। तत्र कौमुदिकारः किं वदति? आद्यादिभ्यः उपसङ्ख्यानम् इत्युक्ते केचन शब्दाः सन्ति येषां विषये अपादान भिन्ने अर्थे अपि तस्य प्रत्ययः भवति। यथा आदि इति शब्दः अस्ति, तस्य विषये सप्तम्यर्थे आदौ इत्यस्य निर्देशार्थं तस्य प्रत्ययः भवति, अतः आदितः इति शब्दः सिद्ध्यति। अनेनैव प्रकारेण मध्ये इत्यस्य निर्देशः मध्यतः, पृष्ठे इत्यस्य निर्देशः पृष्ठतः, पार्श्वे इत्यस्य निर्देशः पार्श्वतः। अनेन प्रकारेण केषाञ्चन शब्दानां विषये अपादाने भिन्ने अर्थे अपि तसि इति प्रत्ययः अत्र अनेन वार्तिकेन उच्यते। अस्मिन् सन्दर्भे बालमनोरमायां तु उच्यते अयं सार्वविभक्तिकः तसिः इत्युक्ते सर्वासामपि विभक्तीनां विषये, केवलम् अपादानस्य विषये इति न, सर्वासामपि विभक्तीनां विषये अस्य प्रयोगः कृतः दृश्यते इति आशयः। अत एव वामे इत्युक्ते वामतः, मध्ये इत्युक्ते मध्यतः, पृष्ठे इत्युक्ते पृष्ठतः, एते सर्वे शब्दाः अवश्यं सिद्ध्यन्ति। एतत् सर्वम् उक्त्वा अस्मिन् पाठे अग्रे कश्चन विशिष्टः शब्दः तस्य असाधुत्वम् अत्र उक्तमस्ति। इदानीम् अस्माभिः दृष्टं सर्वेभ्यः शब्देभ्यः तसि इति प्रत्ययः भवितुम् अर्हति। तर्हि तत्र पुस्तके प्रश्नः कृतः अस्ति, उपरि इत्यस्मात् तसि प्रत्यये कृते उपरितः इति शब्दः भवितुम् अर्हति वा? फ्रॉम अपसाइड, उपरितः इत्यस्मिन् अर्थे बहुभिः छात्रैः अयं शब्दः प्रयुज्यते। तर्हि अस्य शब्दस्य साधुत्वम् अस्ति वा इति प्रश्ने कृते तत्र इदं स्पष्टीक्रियते। आदौ उपरि इति शब्दः कथं सिद्ध्यति इति पश्यामः। तत्र उपरि इति शब्दः तथा च उपरिष्टात् इति तस्मिन्नेव अर्थे प्रयुक्तः शब्दः कथं सिद्ध्यति इति चेत् उपर्युपरिष्टात् इति सूत्रेण प्रथमायाः, पञ्चम्याः, सप्तम्याः अर्थे एतौ द्वौ शब्दौ निपात्येते। इत्युक्ते उपरि इत्यस्य अर्थः एव पञ्चमी विभक्तेः अर्थः, नो चेत् सप्तमी विभक्तेः अर्थः इति अस्ति। उपरि इत्युक्ते ऊर्ध्वायाः दिशः, फ्रॉम अपसाइड, ऊर्ध्वायां दिशि, in the upper direction। अनेन प्रकारेण
पंचमी विभक्तिः नो चेत् सप्तमी विभक्तिः तत्र उपरि इत्यस्मिन् शब्दे उपरिष्टात् इत्यस्मिन् शब्दे एव प्रयुक्ता अस्ति, विहिता अस्ति। अतः एतयोः शब्दयोः स्वयमेव पंचम्याः निर्देशः भवति इति कारणात् एताभ्यां पुनः पंचम्यर्थे तसि प्रत्ययः नैव प्रयोक्तव्यः इति आशयः। So it will be something like from above, which is extra from is unnecessary over there. अतः केवलम् उपरि इति वदामः। फलम् उपरि पतति, the fruit falls from the above. फलम् उपरितः पतति इति न वक्तव्यम्। अनेन प्रकारेण उपरिष्टात् तः इत्यस्यापि असाधुत्वं तत्र प्रतिपादितम् अस्ति। अस्मिन्नेव पाठे अग्रे द्वौ अपि कौचन प्रत्ययौ तत्र उक्तौ स्तः। अस्ताति इति कश्चन प्रत्ययः, अतसुच् इति कश्चन अन्यः प्रत्ययः। तत्र तद्धितप्रकरणे पंचमाध्यायस्य तृतीये पादे इदं सूत्रं वर्तते। दिक् शब्देभ्यः इत्युक्ते दिशावाचकाः ये शब्दाः सन्ति, दिक् शब्देभ्यः पूर्व, अधर, पर, अवर भिन्नाः दिशावाचकाः शब्दाः सन्ति। एतेभ्यः सप्तमी विभक्तेः निर्देशार्थं, पंचमी विभक्तेः निर्देशार्थं, प्रथमा विभक्तेः च निर्देशार्थं अस्ताति इति कश्चन प्रत्ययः भवति। एतत् सर्वम् अस्मिन् पाठे किमर्थम् उक्तम् इति चेत् अत्र अस्माकं पंचमी विभक्तेः सप्तमी विभक्तेः एव चिन्तनं क्रियमाणमस्ति। किञ्च अत्र निर्दिष्टः उपरि उपरिष्टात् इति शब्दः अपि अत्रैव विद्यमानेन सूत्रेण सिद्ध्यति। अतः अस्मिन्नेव पाठे अस्मिन्नेव प्रकरणे अत्र अस्यापि सूत्रस्य अध्ययनम् आवश्यकम् अस्ति। तत्र अस्ताति इति प्रत्ययः पंचमाध्यायस्य तृतीयपादस्य सप्तविंशेन सूत्रेण उच्यते दिक् शब्देभ्यः, दिशावाचकेभ्यः शब्देभ्यः। तत्र वस्तुतः के दिशावाचकाः शब्दाः इति चेत् चत्वारः एव शब्दाः सन्ति। अन्येषां विषये अपवादस्वरूपेण अन्याः प्रत्ययाः विधीयन्ते। अतः केवलं चत्वारः एव शब्दाः, पूर्व, अधर, अवर, पर इति चत्वारः शब्दाः। एतेभ्यः सप्तम्यर्थे, पंचम्यर्थे नो चेत् प्रथमार्थे अस्ताति इति प्रत्ययः भवति। प्रक्रियायाम् अग्रे किञ्चित् परिवर्तनं भवति। पूर्व इत्यस्मात् अस्ताति इति प्रत्यये कृते पूर्व इत्यस्य पुर इति परिवर्तनं कृत्वा पुरस्तात्, वेल नोन वर्ड्स, पुरस्तात्, अधस्तात्, परस्तात्, अवस्तात्, अवरस्तात् एते सर्वे शब्दाः सिद्ध्यन्ति। अत्रापि अधर इति शब्दस्य अध आदेशः, पर इति शब्दस्य पर आदेशः, अव इति शब्दस्य विकल्पेन अव आदेशः, विभाषा अवरस्य इति सूत्रम्। अनेन प्रकारेण एते सर्वे शब्दाः अत्र सिद्ध्यन्ति। तत्र अस्मादेव सूत्रात् अनन्तरं दक्षिणोत्तराभ्याम् अतसुच् इति सूत्रं पाठितमस्ति। अनेन सूत्रेण दिशावाचकौ, कालवाचकौ, स्थानवाचकौ वा दक्षिण तथा उत्तर इत्येतौ शब्दौ एतयोः विषये अस्ताति इति शब्दस्य अपवादस्वरूपेण अतसुच् इति प्रत्ययः क्रियते। दक्षिण तस्य दक्षिणतः, वेरी वेल नोन वर्ड, दक्षिणतः इति भवति। उत्तर इत्यस्य उत्तरतः इति भवति। अनेन प्रकारेण अत्र दक्षिणतः तथा उत्तरतः इत्येते शब्दाः इत्येतौ शब्दौ भवितुम् अर्हतः। अनेन प्रकारेण अस्मिन् पाठे आदौ तसिल् प्रत्ययः तथा च तसि प्रत्ययः एतयोः विवरणं दत्वा तदनन्तरं पूर्व, अधर, अवर, पर, दक्षिण, उत्तर इत्येतेभ्यः शब्देभ्यः अस्ताति तथा अतसुच् इत्येतयोः प्रत्ययोः विधानं कृतमस्ति। तत्र किं स्मर्तव्यम्? आदौ पाठितः तसिल् प्रत्ययः केवलं पंचम्यर्थे एव प्रयुज्यते। तसि इति प्रत्ययः सूत्रेण पंचम्यर्थे उक्तः अस्ति, परन्तु व्याख्याने तस्य सार्वविभक्तिकम् अनुमन्यते।
तदनन्तरं पाठितौ अस्ताति तथा अतसुच् इत्येतौ प्रत्ययौ तु विशेषरूपेण सप्तमी विभक्ति, पंचमी विभक्ति तथा च प्रथमा विभक्ति इत्येतेषाम् अर्थस्य निर्देशार्थं प्रयुज्येते। अत्र भवतां पुस्तके विद्यमानस्य 12,100तमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 11,100तमः पाठः पुरः तथा पुरस्तात् किञ्च पुरतः इत्येतेषां शब्दानां साधुत्वं प्रतिपादयति। तत्र एते त्रयः अपि शब्दाः पुरः, पुरस्तात् तथा पुरतः एते त्रयः अपि शब्दाः भाषायां प्रयुज्यन्ते। फ्रॉम द फ्रंट, इन द फ्रंट इति अर्थः अस्ति। एतेभ्यः पुरः इति शब्दः तथा च पुरस्तात् इति शब्दः एतयोः द्वयोः शब्दयोः सिद्धिः बहु सरला अस्ति। एतयोः प्रयोगः अपि साहित्ये बहुत्र दृश्यते। मेघदूतं स्वीकुर्मश्चेदेव तत्र पूर्वमेघे तस्य स्थित्वा कथमपि पुरः इति पुरः शब्दः अस्ति। तस्मिन्नेव काव्ये उत्तरमेघे शब्दाख्येयं यदपि किलते यः सखीनां पुरस्तात् इत्यत्र पुरस्तात् इति शब्दः अस्ति। समानः एव अर्थः फ्रॉम द फ्रंट, इन द फ्रंट इति अत्र आशयः। सप्तमी पंचमी उभयोः विभक्त्योः अर्थे अयं शब्दः प्रयुज्यते। तत्र पुरः इति शब्दः कथं सिद्ध्यति इति चेत् पूर्वधरावराणाम् असि पुरधवश्चैषां 5339 this sutram, it is in the same sequence as the astati. So astati pratyayस्य यः सन्दर्भः सप्तमी पंचमी प्रथमा तस्मिन्नेव सन्दर्भे अत्र पूर्वाधरावराणाम् असि पुरधवश्चैषाम् इति सूत्रेण असि इति प्रत्ययः पूर्वशब्दात् पाठ्यते। पुरः इति तत्र रूपं सिद्ध्यति। पुरस्तात् इति शब्दः तु दिक्शब्देभ्यः सप्तमी पंचमी प्रथमाभ्यः पूर्वस्मिन्नेव स्लाइड मध्ये अस्माभिः पुरस्तात् इति शब्दः अत्र लिखितः आसीत्। सो वी हैव ऑलरेडी सीन दिस। अतः पुरस्तात् इति शब्दः दिक्शब्देभ्यः सप्तमी पंचमी इति सूत्रेण पूर्वशब्दात् अस्ताति प्रत्यये कृते सिद्ध्यति। अनेन प्रकारेण पुरः तथा पुरस्तात् इत्येतयोः द्वयोः शब्दयोः सिद्धिः अत्र दत्ता अस्ति। इदानीम् अस्याम् आवल्यां विद्यमानः तृतीयः शब्दः पुरतः इति अपि साहित्ये प्राचुर्येण प्रयुक्तः दृश्यते। पुरतः इति शब्दस्य शिष्टप्रयोगाः अपि बहवः सन्ति। कुमारसम्भवे अस्ति, मालतीमाधवे, अमरकोशे, विश्वकोशे, यादवाभ्युदये बहुषु स्थलेषु पुरतः इति शब्दस्य प्रयोगाः अस्माभिः दृश्यन्ते। शिष्टैः अपि अयं शब्दः अवश्यं भाषायां प्रयुक्तः श्रूयते। तर्हि पुरतः इति शब्दस्य साधुत्वं कथं वक्तव्यम् इति चेत् पुरतः इति शब्दस्य साधुत्वज्ञापनं किञ्चित् क्लेशाय अस्ति। सरलरूपेण तस्य साधुत्वं वक्तुं न शक्यते। किमर्थं न शक्यते? सो तत्र तः इति अन्ते अस्ति। अतः पूर्वमेव अस्माभिः दृष्टं तत्र तसिल् इति प्रत्ययः भवेत्, तसि इति प्रत्ययः भवेत्। तत्र पुरतः इति सरलरूपेण भवितुम् अर्हति, परन्तु तसि प्रत्यये कृते पूर्व इत्यस्य शब्दस्य पुर इति आदेशः न भवेत्। So if you want to attach a tasi pratyay, you have to take a proper word like purva. पूर्व इत्यस्मात् तसि प्रत्यये कृते तत्र पुर इति आदेशः न सम्भवति, तस्य सूत्रं नास्ति। अतः तसि प्रत्यये कृते पूर्वतः इति शब्दः भवेत्, पुरतः इति शब्दः न भवेत्। अपि तु केन सूत्रेण तर्हि पुर इति आदेशः भवति? Once again we have seen it on the previous slide. पुरस्तात् इत्यस्य विषये पूर्व इत्यस्य पुर इति आदेशः भवति, परन्तु एतादृशे आदेशे कृते तत्र अस्ताति इति प्रत्ययः भवति।
नो चेत् पूर्व इत्यस्य पुर आदेशे कृते असि इति प्रत्ययः भवति। अतः पूर्व इत्यस्मात् पुरतः इति शब्दस्य सिद्धिः नैव शक्या। Either you will get the pura adesha but you will get a wrong pratyaya, or you will get the correct pratyaya but you will not get the adesha. So tasi pratyaye krute pura iti adeshah न भवति, pura adeshe krute tasi pratyayah न भवति। अतः पुरतः इति शब्दस्य साधुत्वं कथम? So obviously there are so many prayogas over there, we have to justify it. pura iti शब्दस्य साधुत्वं कथम इति चेत् प्रामादिकमेव इति बहवः। अस्ताति च इत्यस्मिन् सूत्रे तत्त्वबोधिन्याम् आदौ अयं पक्षः उपस्थापितः अस्ति। This is wrong. 100 people make a mistake does not make it correct. It is wrong. प्रामादिकमेव कालिदासेन प्रयोगः कृतः अस्ति, भवभूतिना प्रयोगः कृतः अस्ति, तथापि प्रामादिकमेव इति बहूनां वैयाकरणानां तत्र मतम् इति पक्षः तत्त्वबोधिन्याम् आदौ उपस्थापितः वर्तते। परन्तु प्रामादिकमेव इति तु सरलम्, इट्स लाइक अ वे आउट। यू डोंट वांट टू पुट योर एफर्ट्स इन डेरिवेशन, सो यू जस्ट डू अ वे आउट एंड से प्रामादिकम्। अतः कैश्चन वैयाकरणैः तत्र किञ्चित् चिन्तनं कृत्वा अस्य शब्दस्य साधुत्वं कथं ज्ञापयितुं शक्यते इत्यस्मिन् विषये कश्चन ऊहः, कश्चन निर्णयः कृतः अस्ति। तत्र तैः किमुच्यते? अत्र पश्यामः, दक्षिणोत्तराभ्याम् अतसुच इत्यस्मिन् सूत्रे अतसुच इति प्रत्ययः अस्ति। दक्षिण इति शब्दात् अतसुच इति प्रत्यये कृते दक्षिणतः इति भवति। उत्तर शब्दात् अतसुच प्रत्यये कृते उत्तरतः इति भवति। इदानीम् एते वैयाकरणाः एनं प्रश्नं पृच्छन्ति, अस्मिन् सूत्रे अतसुच इत्यस्य स्थाने तसुच इति प्रत्ययः क्रियते चेत् किं भवेत्? So instead of having an atasuch pratyaya, why put an extra akara, put tasuch pratyaya? तत्र किं भवति? दक्षिण प्लस तसुच will be दक्षिणतः, उत्तर प्लस तसुच will be उत्तरतः. So essentially दक्षिणोत्तराभ्याम् अतसुच इत्यस्मिन् सूत्रे अतसुच इत्यस्य स्थाने तसुच इति वदामश्चेदपि तादृशौ एव शब्दौ सिद्ध्यतः। अतः अत्र अतसुच इति अकारः किमर्थम् उक्तः इति चेत् कश्चन अन्यः शब्दः अन्यत् प्रातिपदिकं तत्र अवश्यं भवेत्, यस्य विषये सः अकारः तत्र साधुत्वं प्राप्नुयात्। Panini will not put any letter in Ashtadhyayi or in a pratyaya randomly. So the very fact that he has put an a letter in the beginning means that there will be some pratipadika for which a will be useful. Because for Dakshina word a is useless. Dakshina plus atasuch will still be Dakshinataha because Nakarottara akara gets removed in the prakriya, or Dakshina plus tasuch will be Dakshinataha. Same for Uttara also. सो केवलं दक्षिण उत्तर शब्दौ तत्र आवश्यकौ स्तः चेत् अकारस्य प्रयोजनं नास्ति। अतः अकारस्य तत्र उपस्थिति एव अस्य ज्ञापकं यत् अयम् अतसुच प्रत्ययः कस्माच्चित् अन्यात् शब्दात् भवेत्, अतः पुर इत्यस्मात् शब्दात् तस्य विधाने कृते। So you derive a pura word and you apply an atasuch pratyaya on the top of it to get puratah. अतः अत्र पुर अग्रगमने तौदादिकः इत्यस्मात् शब्दात् इत्यस्मात् धातोः क्विप् इति प्रत्ययः कृत्संज्ञक प्रत्ययः क्रियते। पुर इत्यस्मात् शब्दात् क्विप् प्रत्यये कृते पुर इति प्रातिपदिकं तत्र अतसुच प्रत्यये कृते पुरतः इति शब्दः सिद्ध्यति। नो चेत् पुर इत्यस्मात् एव धातोः अच इति प्रत्यये कृते पुर फुल रेफ पुर इति शब्दः सिद्ध्यति। अस्मात् शब्दात् पुनः अतसुच प्रत्यये कृते पुरतः इति शब्दः सिद्ध्यति। अनेन प्रकारेण अतसुच इति प्रत्ययस्य अकारस्य ज्ञापकरूपेण ग्रहणं कृत्वा पुर प्लस क्विप इत्यस्मात् अतसुच प्रत्यये कृते
नो चेत् पुर इति अकारान्तात् शब्दात् अतसुच् प्रत्यये कृते पुरतः इति शब्दस्य साधुत्वं प्रतिपाद्यते इति एकं साधुत्वचिन्तनम् इति एका पद्धतिः। अग्रे अपि कुत्रचित् उच्यते निपातनात् साधुत्वम्। पुरतः इति शब्दः बहुषु साहित्येषु बहुषु काव्येषु कोशेषु अपि निर्दिष्टः अस्ति। अतः एते सर्वेपि पंडिताः तु दोषं न कुर्युः इति चिन्तयित्वा निपातनेन अस्य साधुत्वं स्वीक्रियते। कोशेषु अस्य प्रदर्शनात् शिष्टप्रयोगात् निपातनात् अस्य साधुत्वं स्वीक्रियते इति तृतीयः पक्षः। सो थ्री पक्षास्। प्रथमः पक्षः प्रामादिकमेव, द्वितीयः पक्षः अतसुच् प्रत्ययेन साधुत्वं, तृतीयः पक्षः निपातनात् साधुत्वं, चतुर्थः पक्षः नो चेत् चतुर्थं समाधानं किमिति चेत् तस्सी इति सार्वविभक्तिकः अस्ति। सर्वेभ्यः शब्देभ्यः अस्य प्रत्ययस्य विधानं भवितुमर्हति। अतः पुर सेम् धातु इत्यस्मात् धातोः इगुपदज्ञाप्रीकिरक्कः इति सूत्रेण क इति प्रत्यये कृते पुर इति शब्दः सिद्ध्यति। अस्मात् शब्दात् तसि इति प्रत्यये कृते पुरतः इति शब्दः भवितुम् अर्हति। So pura can also be derived using acha, as you can see on this line. In this derivation, they use a ka pratyaya. So pura ityasmat ka pratyये कृते pura इति शब्दः सिद्ध्यति। पुर इत्यस्मात् तसि इति प्रत्यये कृते पुरतः इति अत्र शब्दः भवितुम् अर्हति। अयं प्रकारः सर्वोत्तमः। सो आउट ऑफ ऑल फोर ऑफ दीज अयं प्रकारः सर्वोत्तमः इति अत्र रसगंगाधर टीकायां निर्देशः वर्तते। इत्युक्ते पुरतः इति शब्दस्य ये बहवः निर्देशाः नो चेत् यानि बहूनि समाधानानि वर्तन्ते तेषु इदम् अन्तिमं समाधानम् उचितम् इति तत्र निर्देशः रसगंगाधर टीकायां वर्तते। अनेन प्रकारेण अस्मिन् पाठे पुरतः इति शब्दस्य साधुत्वज्ञापने विद्यमानः क्लेशः तथा च तदनन्तरम् अस्य शब्दस्य साधुत्वं कथं स्वीकर्तव्यम् इति सर्वं प्रतिपादितमस्ति। अत्रैव भवतां पुस्तके विद्यमानस्य 11अधिकशततमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 16अधिकशततमः पाठः तत्कालीनादीनां शब्दानां साधुत्वं स्वीकर्तव्यम् उत असाधुत्वं स्वीकर्तव्यम् इत्यस्मिन् विषये किञ्चित् विदधाति, किञ्चित् स्पष्टीकरोति। तत्र भाषायां बहुभिः छात्रैः बिकॉज ऑफ द इम्पैक्ट ऑफ रीजनल लैंग्वेजेस और व्हाटएवर तत्कालीनः, समकालीनः, समानकालीनः, पूर्वकालीनः, उत्तरकालीनः एतादृशाः शब्दाः प्रयुज्यन्ते। एते सर्वेपि शब्दाः असाधवः सन्ति। We are starting with the Siddhanta. So these words are not correct. We should not be using them. This is the fundamental thing. So we should not be using them. अत्र अग्रे अस्मिन् पाठे किं कृतमस्ति इति चेत् साहित्ये एते सर्वे शब्दाः यत्र कुत्रचित् प्रयुक्ताः दृश्यन्ते तेषां कथञ्चित् साधुत्वज्ञापनं कृतमस्ति, परन्तु अस्माकं कृते एते शब्दाः असाधवः एव, अस्माभिः एतेषां प्रयोगः न करणीयः। एतेषां स्थाने किं वक्तव्यम् इति चेत् तत्कालिक, डोंट से तत्कालीन, यू से तत्कालिक, समकालिक, समानकालिक, पूर्वकालिक, उत्तरकालिक, अनेन प्रकारेण सर्वत्र कालाठ्ञ इति सूत्रेण ठञ् प्रत्यये कृते अत्र एते सर्वे शब्दाः सिद्ध्यन्ति। स्त्रीत्वे सर्वत्र नीप् इति प्रत्ययः। So this huge sutram tiddhane, there is a ठञ् sitting hidden over here. So because of that नीप् प्रत्ययः भवति। तत्कालिकी, समकालिकी, समानकालिकी इति सर्वे शब्दाः अत्र सिद्ध्यन्ति।
अतः पुनरेकवारं वदामि, एते तत्कालीनादयः शब्दाः असाधवः एव. This has been explained again and again in the commentaries. So Siddhanta Kaumudi says, कथं तर्हि समकालीनं प्राक्कालिकम् अपभ्रंशाः एव अनुचिताः शब्दाः. तत्त्वबोधिन्यां पुरतः इति शब्दस्य एकस्मिन् स्थले असाधुत्वं यत्र उक्तमस्ति, तत्र समकालीनशब्दसदृशं तस्य असाधुत्वम् अस्ति इति उच्यते. पुरतः इति शब्दः समकालीन प्राक्कालीनवत् प्रामादिकम् इति तत्र निर्देशः वर्तते. अतः तेषां स्थाने तत्कालिक समकालिक एतादृशः शब्दः प्रयोक्तव्यः. तात्कालिक इति शब्दः अपि भवितुमर्हति. तत्र व्युत्पत्तिः भिन्ना अस्ति, परन्तु तस्मिन्नेव अर्थे अस्य शब्दस्य प्रयोगः भवितुमर्हति. तत्काले भव इत्यत्र विद्यमानेन केनचित् वार्तिकेन अयं शब्दः सिद्ध्यति. अतः तत्कालिक इति वक्तुं शक्यते, तात्कालिक इति वक्तुं शक्यते. तत्कालीन इति शब्दः असाधु इति आदौ एव वदामि. इदानीं पश्यामः, कुत्रचित् शिष्टैः अपि तत्कालीनादयाः शब्दाः प्रयुक्ताः दृश्यन्ते. मुक्तावल्याम् अस्ति, भागवते अस्ति. केषुचन स्थलेषु, प्राचुर्येण तु नास्ति, परन्तु केषुचन स्थलेषु एतादृशः प्राक्कालीनः, तत्कालीनः, समकालीनः एतादृशः शब्दः प्रयुक्तः दृश्यते. तर्हि किं करणीयं? स्थितस्य गतिः चिन्तनीया. यत्किमपि पंडितैः प्रयुक्तमस्ति तस्य कथंचित् साधुत्वं वक्तव्यम्. स्थितस्य गतिः चिन्तनीया इति न्यायेन कथंचित् एतेषां सर्वेषां शब्दानां साधुत्वं ज्ञाप्यते. कथं ज्ञाप्यते इति चेत्, तत्र कालाठ्य इति सूत्रमस्ति. सो दिस इज द सेम सूत्रम दैट इज यूज्ड फॉर तत्कालिक, समकालिक. एते सर्वे शब्दाः सन्ति. एतेषां विषये कालाठ्य इति सूत्रम् अस्माभिः निर्दिष्टं. तदेव सूत्रं, तस्य सूत्रस्य योगविभागः क्रियते. कालाठ्य इति सूत्रस्य योगविभागं कृत्वा कालात् इति भिन्नं सूत्रं स्वीकृत्य तत्र खय नो चेत् ख इति प्रत्ययः अनुवृत्तिरूपेण स्वीक्रियते. So you have कालाठ्य, break that sutra. कालात् becomes the first sutram. अस्मिन् सूत्रे पूर्वस्मात् सूत्रात् ख इति प्रत्ययः नो चेत् खय इति प्रत्ययः स्वीक्रियते. कालात् खः, कालात् खय इति तत्र नूतनं हाइपोथेटिकल सूत्रं सिद्ध्यति. अनेन सूत्रेण काल प्लस ख, कालीन, समानकालीन, तत्कालीन, उत्तरकालीन, प्राक्कालीन इत्येताः शब्दाः भवितुम् अर्हन्ति. एतेषां सर्वेषाम् इत्युक्ते तत्कालीन, उत्तरकालीन इत्येतेषां शब्दानां स्त्रीत्वे विवक्षिते टाप् प्रत्यये कृते समानकालीना, तत्कालीना, प्राक्कालीना इति सर्वे शब्दाः भवितुम् अर्हन्ति. अनेन प्रकारेण, one last time let me repeat this, तत्कालीनादयः शब्दाः भाषायाम् असाधवः एव, अस्माभिः नैव प्रयोक्तव्याः. परन्तु कुत्रचित् शिष्टैः एतेषां प्रयोगः कृतः दृश्यते. तत्र कालाठ्य इति सूत्रस्य योगविभागेन एतेषां साधुत्वं प्रतिपादितम् अस्ति. अत्रैव भवतां पुस्तके विद्यमानस्य 16अधिकशततमस्य पाठस्य अध्ययनं समाप्तम्. भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 20अधिकशततमः पाठः अधीन इति शब्दस्य साधुत्वस्य विषये किञ्चित् स्पष्टीकरोति. तत्र अधीन इति शब्दः बहुषु समासेषु दृश्यते. ईश्वराधीनः, राजाधीनः, दैवाधीनः इति बहूनि उदाहरणानि. एते सर्वेपि शब्दाः सप्तमी तत्पुरुष समासेन सिद्ध्यन्ति. ईश्वरे अधि इति तत्र विग्रहः क्रियते. इट्स अ स्लाइटली अनकन्वेंशनल विग्रह. ईश्वरे अधि गिव्स ईश्वराधीनः. ईश्वरस्य नियन्त्रणे अस्ति, राज्ञः नियन्त्रणे अस्ति, दैवस्य नियन्त्रणे अस्ति इति तत्र आशयः. ईश्वराधीनः इत्यत्र सप्तमी तत्पुरुष समासः. तत्र प्रक्रिया एतादृशी. So this prakriya has been explained or at least quickly mentioned in your book. So we will take a quick look at the prakriya.
ईश्वर, राजन, दैव, अत्र केवलं स्वामी रूपकाः शब्दाः, the words that will indicate a स्वामी, मास्टर्, तादृशाः शब्दाः एव अत्र प्रयुज्यन्ते। ईश्वरः, राजन्, दैव इत्येतेषां सर्वेषां योगे अधीश्वरे इति सूत्रेण अधि इति शब्दः तत्र विधीयते। अस्य शब्दस्य योगे सप्तमी विभक्तिः भवति। So first there is no saptami, you just have ईश्वर, अधि इत्यस्य योगे ईश्वर इत्यस्य सप्तमी विभक्तिः भवति। यस्मादधिकं यस्य च ईश्वरवचनं तत्र सप्तमी इति सूत्रम्, अतः तत्र ईश्वरे अधि इति प्रयोगः सिद्ध्यति। And with that ईश्वरे अधि, now you can do the सप्तमी तत्पुरुष समास, सप्तमी षण्डैः इत्यत्र विद्यमाने षण्डादिगणे अधि इति शब्दः अस्ति, अतः अत्र सप्तमी तत्पुरुष समासः भवति। सप्तमी तत्पुरुष समासे कृते अन्ते ख इति समासान्त प्रत्ययः भवति। What is a समासान्त प्रत्यय? तद्धित प्रत्ययानाम् एव कश्चन लघुगणः समासान्त प्रत्ययः नाम्ना ज्ञायते। So in this sheet you can see this last entry, samasanta. So a small group of tadhita pratyayas is called samasanta pratyayas. The reason why they are called samasanta pratyayas is that these pratyayas are always added at the end of a samasa. सर्वेषां समासानां कृते न भवति, परन्तु बहुषु समासेषु अन्ते कश्चन नूतनः प्रत्ययः तत्र विधीयते। यथा अत्र ईश्वर इति पूर्वपदम्, अधि इति उत्तरपदं, तत्र अषडक्षाश्रितं वलं कर्म एंड सो ऑन अनेन सूत्रेण अत्र ख अत्र लिखितमस्ति अध्युत्तरपदात्, अधि इति अत्र उत्तरपदरूपेण विद्यते, तत्र ख इति समासान्त प्रत्ययः। आयनेयीनीय फडकच्छकां प्रत्ययादीनाम् इति सूत्रेण तस्य ईन आदेशः, यस्येति च इति धकारोत्तर इकारस्य लोपः, ईश्वराधीन इति शब्दः अत्र सिद्ध्यति। So understand what is happening. यद्यपि अस्माभिः ईश्वराधीन इति शब्दः श्रूयते, तथापि तत्र ईश्वरे अधीनः, ईश्वरस्य अधीनः इति विग्रहः नास्ति। वस्तुतः तत्र अधीनः इति शब्दः एव नास्ति। अधीन is automatically generated because of the ख प्रत्यय, otherwise it is just अधि followed by ख। अतः समास प्रक्रियायाम् अधीन इति वर्णक्रमः सिद्ध्यति, समासं विना केवलम् अधीन इति शब्दः नैव विद्यते, नैव सिद्ध्यति इति अत्र आशयः। तर्हि स्टैंड अलोन अधीन इति शब्दः साधु अस्ति वा? मम अधीनम् इति प्रयोगः अस्माभिः कर्तुं शक्यते वा इति प्रश्नः अत्र उदेति। अतः अधीन इति शब्दः केवलं सप्तमी तत्पुरुष समासस्य अन्ते ख प्रत्यये कृते एव सिद्ध्यति। तर्हि केवलः अधीन शब्द प्रयोगः साधु वा इति प्रश्ने प्राप्ते तत्र शिष्टाः प्रमाणं भाष्यकारेण स्वयमपि अधीनः इति शब्दस्य प्रयोगः भाष्ये कृतः अस्ति। अचः परस्मिन् पूर्वविधौ इत्यत्र भाष्ये वक्तरि अधीनः, अनेन प्रकारेण समासं विना अधीन इति केवल शब्दस्य प्रयोगः भाष्यकारेण कृतः अस्ति। अतः वैयाकरणैः अस्य साधुत्वम् अवश्यं स्वीक्रियते, दिस इज एन एक्सेप्टेबल वर्ड, परन्तु तस्य व्युत्पत्तिः का इति चेत् अव्युत्पन्नः अयं शब्दः इति वैयाकरणानाम् अत्र निर्णयः। So there are some words in the language for which the prakriti and the pratyaya cannot be separated out. एते शब्दाः अव्युत्पन्नाः शब्दाः इति उच्यन्ते। अयम् अव्युत्पन्नः शब्दः इति निर्णयः is a granted, given to you. Don't think about prakriti pratyaya vibhaga iti आशयः। अतएव अस्य सूत्रस्य प्रदीप व्याख्याने कैयटेन एकं वाक्यं तत्र निर्दिष्टमस्ति, अध्युत्तरपदात् ख विधानात् अव्युत्पन्नः आयत्तार्थवृत्तिः अधीन शब्दः। आयत्त means adhina. So adhina is actually more familiar to us, but the synonym for adhina is ayatta,
he uses that synonym to explain the meaning of adhina. So ayattartha vrittihi, ayatta ityasmin arthe adhina, dependent iti arthah, अस्मिन् अर्थे अधीनः शब्दः विद्यते, अयम् अव्युत्पन्नः शब्दः इति वैयाकरणानां निर्णयः इति कैयटेन अपि अत्र अव्युत्पन्नः इति स्पष्टरूपेण निर्देशः प्रदीपे कृतः अस्ति. परन्तु, of course, if there is no parantu, then there is no fun in grammar. So parantu कोशेषु अधीन शब्दस्य काचित् व्युत्पत्तिः अपि निर्दिश्यते. कथं तस्य व्युत्पत्तिः निर्दिश्यते इति चेत् अधीन इत्यत्र विद्यमानः इन् इति अंशः प्रभुः इत्यस्मिन् अर्थे स्वीक्रियते. So they say that the in part is indicator of prabhu. So in iti शब्दः प्रभु इत्यस्मिन् अर्थे स्वीकृत्य इनम् अधिगतः इत्यनेन स्वरूपेण अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति वार्तिकेन कथञ्चित् तत्पुरुषसमासं कृत्वा अधीन इति शब्दः साध्यते. अमरकोशस्य व्याख्याने काचित् अन्या व्युत्पत्तिः तत्र दीयते. तत्र अधि इत्यस्य उपरि इति अर्थः कृतः अस्ति. इन इत्यस्य प्रभु इति अर्थः. अधि अस्य इनः सन्ति. So on the top of him is the Lord. So essentially he is dependent on the Lord. So adhi इत्युक्ते उपरि अस्य इनः प्रभवः ईश्वराः सन्ति सः अधीनः इति अन्य प्रकारेण तत्र व्युत्पत्तिः दीयते. अतः अधीन इति शब्दः अव्युत्पन्नः इति एकं मतं, तत्र इनम् अधिगतः इति अपरं मतं, तत्र अधि अस्य इनः सन्ति इति तृतीयं मतं इति भिन्नैः प्रकारैः अत्र अस्य शब्दस्य व्युत्पत्तेः विषये चिन्तनं कृतं दृश्यते. अस्य शब्दस्य भाषायां प्रयोगः कथं भवति? Now that we have accepted that it is a valid word, how do you use the word? तर्हि अयं शब्दः द्रव्यस्य विशेषणरूपेण प्रयुज्यते. इत्युक्ते यस्मिन् पदार्थे स्वामित्वम् अस्ति तस्य विशेषरूपेण अस्य शब्दस्य प्रयोगः भवति. The one that is owned. So for example, if you own a land, you can say bhumihi mama adhina. When you own the land, you have the swamitvam on the bhumi. You are the swami of the bhumi. So you have the swamitvam on the bhumi. Yasmin padarthe swamitvam asti. Tatra tasya visheshana rupena ayam shabdaha bhumihi adhina. Mama adhina. Iti vakyam sadhu. अत्र मम अधीना इत्यत्र षष्ठी तत्पुरुष समासं कृत्वा भूमिः मदधीना इति अपि साधु. अत्र किं ज्ञातव्यमिति चेत् अधीन इति शब्दः भूमिः इत्यस्य विशेषणरूपेण प्रयुज्यते. So adhina is used to indicate an object that belongs. It is not used in the sense of belongingness. So भाव इति अर्थः नास्ति. अतः भूमिः मम अधीने वर्तते इति प्रयोगः न करणीयः. अधीन, just like the way you will say pushpam shuklam asti, in the same way you will say bhumihi adhina asti. Bhumihi adhine asti iti na vaktavyam. Again, this is how we usually speak in regional languages. परंतु संस्कृते तु भूमिः मम अधीना अस्ति इति वक्तव्यम्. अधीन शब्दस्य प्रयोगः गुणरूपेण न भवति. अधीने इति न वक्तव्यम्. तादृशं वक्तव्यं चेत् भाववाचकस्य शब्दस्य प्रयोगः. So you can say भूमिः मम आधिन्ये वर्तते, or you can say भूमौ मम आधिन्यं वर्तते. अनेन प्रकारेण आधिन्य शब्दस्य प्रयोगः सप्तम्यर्थे भवितुमर्हति. परन्तु अधीन इति शब्दः तु द्रव्यस्य विशेषणरूपेण एव प्रयोक्तव्यः. अनेन प्रकारेण अत्र अस्मिन् पाठे अधीन इति शब्दः मूलरूपेण तु सप्तमी तत्पुरुष समासे दृश्यते, परन्तु भाष्यकारेण प्रयोगः कृतः अस्ति. अतः तस्य साधुत्वं, तथा च तस्य व्युत्पत्तिः कथं भवति, तथा च तस्य प्रयोगः वाक्येषु कथं करणीयः इति सर्वं विस्तरेण चिन्तितं निर्दिष्टम् उक्तं वर्तते.
अत्रैव भवतां पुस्तके विद्यमानस्य 20+100तमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 23+100तमः पाठः मूर्च्छित इति शब्दस्य साधुत्वस्य विषये प्रतिपादनं करोति। तत्र मूर्च्छित इति श्रुत्वा अयं शब्दः कृदन्तः भवेत् इति प्राथमिकः निष्कर्षः प्रायेण बहूनां मनसि उत्पद्यते, परन्तु तत्र मूर्च्छित इति प्रातिपदिकं कृत् प्रक्रियया अपि सिद्ध्यति, तद्धित प्रक्रियया अपि सिद्ध्यति इति अत्र विशेषः ज्ञेयः। तत्र मूर्च्छित इति कृत्संज्ञके शब्दे मूर्च्छा इति मूलरूपेण भ्वादिगणस्य धातुः विद्यते। अस्य धातोः विषये अपि पूर्वम् अस्माभिः किञ्चित् दृष्टम् अस्ति। झटिति पुनरावर्तनं करोमि। मूर्च्छा इत्यस्मिन् धातौ औपदेशिकस्वरूपे दीर्घः इत्युक्ते मूर्च्छा इति नास्ति, तत्र चकारः अपि नास्ति। अस्य धातोः मूर्च्छ, मूर्च्छ इत्यादीनि उच्चारणानि अशुद्धानि एव सन्ति। अस्मिन् धातौ मूलरूपेण ह्रस्वः उकारः विद्यते। तत्र प्रक्रियायाम् उकारस्य दीर्घः भवति, कुत्रचित् हलिच इति भवति, कुत्रचित् उपधायाञ्च इत्यनेन भवति। So depending on how the prakriya goes, one of these sutras will do a दीर्घादेश। तदनन्तरम् अचोरहाभ्यां द्वे इति छकारस्य विकल्पेन द्वित्वे कृते, तदनन्तरं खरिच इति चर्त्वे कृते छकारः विधीयते। अनेन प्रकारेण मूर्च्छा इत्यस्मात् धातोः अग्रे मूर्च्छा, मूर्च्छति, मूर्च्छित इत्येते सर्वे शब्दाः सिद्ध्यन्ति। अत्र किं ज्ञातव्यं, पूर्वमपि बहुवारम् अस्माभिः दृष्टमस्ति, केवलं झटिति पुनरेकवारं वदामि। अस्मिन् शब्दे छकारस्य जायमानं द्वित्वं विकल्पेन एव भवति, अतः यत्र यत्र मूर्च्छित इति केवल छकारेण सह प्रयोगः दृश्यते, तत्र तत्र सर्वत्र मूर्च्छित इति चकार घटितः प्रयोगः अपि साधु ज्ञेयः। So anytime you see one of these two words, the other word can also come over there. They can be used interchangeably. इति तु सर्वं मूर्च्छा इति धातोः विषये आसीत्। इदानीं मूर्च्छित इति शब्दस्य विषये किञ्चित् पश्यामः। तत्र यथा पूर्वम् उक्तं, मूर्च्छित इति शब्दः कृद्वृत्तिरूपेण अपि दर्शयितुं शक्यते, तद्धितवृत्तिरूपेण अपि तस्य साधुत्वं वक्तुं शक्यं। तत्र कृद्वृत्तिरूपेण अस्य शब्दस्य साधुत्वं कथम् इति पश्यामः। तत्र प्रायेण भासते मूर्च्छ इति शब्दात् क्त प्रत्यये कृते मूर्च्छित इति भवेत्, परन्तु वस्तुतः मूर्च्छा इति धातोः अयम् अकर्मकः धातुः अस्ति, अतः अस्मात् धातोः कर्तरिक्त प्रत्ययः भवितुम् अर्हति। गत्यर्था कर्मक इति सूत्रेण अस्मात् धातोः कर्तरिक्त प्रत्यये कृते प्रक्रियायाम् आदितश्च इति सूत्रेण इडागमः निषिध्यते। मूर्च्छा इति आदित् धातुः अस्ति, अतः अत्र इडागमः निषिध्यते। इडागमस्य निषेधे कृते अग्रे राल्लोपः इत्यनेन छकारस्य लोपः, हलिच इत्यनेन दीर्घः इति सर्वं कृत्वा मूर्त इति अन्ते रूपं सिद्ध्यति। मूर्च्छ धातोः क्त प्रत्ययान्तरूपं किम् इति पृच्छामश्चेत् मूर्तः, यथा रामः मूर्तः कर्तरिक्तः अस्ति, एवमेव मूर्च्छ धातोः क्तवतु प्रत्ययान्तरूपं मूर्तवत्, रामः मूर्तवान् इति वक्तुं शक्यते। इदानीं, now here is something where some interesting part starts. मूर्च्छा इति धातोः यदि भावे क्त प्रत्ययः भवति, यथा निष्ठा इति सूत्रेण सर्वेभ्यः अपि धातुभ्यः भावे कर्मणि च क्त प्रत्ययः सम्भवति। अयं धातु अकर्मकः अस्ति, अतः भावे क्त प्रत्ययः भवति। यत्र भावे क्त प्रत्ययः भवति तत्र विभाषा भावादिकर्मणोः इति सूत्रेण क्त प्रत्ययस्य
विकल्पेन इडागमः भवति। इडागमः क्रियते चेत् मूर्छ प्लस ई प्लस त मूर्छित इति अपि प्रातिपदिकं सिद्ध्यति। अतः कर्तरिक्त प्रत्ययः यदा प्रयुज्यते तदा मूर्त इति शब्दः, भावेक्त प्रत्यय यदा प्रयुज्यते तदा विकल्पेन मूर्छित पक्षे मूर्त इति रूपद्वयं शब्दद्वयं सिद्ध्यति। परन्तु अत्र भावे विधानात् अस्य शब्दस्य केवलं नपुंसके एव प्रयोगः भवति, रामेण मूर्छितम् नो चेत् रामेण मूर्तम् इति। अतः अत्र कः निर्णयः इति चेत् मूर्छ धातोः कर्तरिक्त प्रत्यये कृते मूर्त इति प्रातिपदिकम्, भावेक्त प्रत्यये कृते मूर्त तथा मूर्छित इति द्वे प्रातिपदिके, परन्तु एतयोः नपुंसके एव प्रयोगः इति आशयः। क्तवतु प्रत्ययस्य विषये एतादृशं भवति वा इति चेत् क्तवतु प्रत्ययः भावे न प्रयुज्यते, क्तवतु प्रत्ययः केवलं कर्तरि एव प्रयुज्यते, अतः तस्य विषये विभाषाभावादिकर्मणोः इति सूत्रस्य न किञ्चन प्रयोजनम्, अतः तस्य विषये इडागमस्य न प्रसङ्गः। अतः मूर्च्छधातोः मूर्तवत् नो चेत् मूर्तवान् इत्येव क्तवतु प्रत्ययान्तरूपम्। परन्तु क्त प्रत्ययस्य विषये तु कर्तरि मूर्त इति रूपं, भावे मूर्तं नो चेत् मूर्छितम् इति रूपद्वयं सिद्ध्यति। इदानीं मूर्छित इति शब्दः तद्धितवृत्त्या कथं सिद्ध्यति इति पश्यामः। तत्र तद्धितवृत्तौ मूर्छा इति मूलरूपेण प्रातिपदिकं स्वीक्रियते। मूर्छा अस्य संजाता, the one who has become unconscious, मूर्छा अस्य संजाता, अस्मिन् अर्थे मूर्छा इति शब्दात् तदस्य संजातम् इति तारकादिभ्यः इतच् इति सूत्रेण इतच् इति प्रत्ययः विधीयते। इतच् इति तद्धितप्रत्ययः तारकादिगणे विद्यमानेभ्यः शब्देभ्यः अस्य प्रत्ययस्य प्रयोगः भवति। तारकादिगणः आकृतिगणः अस्ति, तत्र मूर्च्छा इति शब्दं स्वीकृत्य अस्य शब्दस्य मूर्छित नो चेत् अस्मात् शब्दात् इतच् प्रत्यये कृते मूर्च्छा प्लस इतच् आकारस्य लोपं कृत्वा मूर्छित इति तद्धितान्तशब्दः सिद्ध्यति। मूर्छा अस्य संजाता, सः मूर्छितः नो चेत् विकल्पेन द्वित्वे कृते मूर्छितः इति अपि सिद्ध्यति। अनेनैव प्रकारेण मूर्छितवत् इति शब्दस्य अपि तद्धितवृत्तिः दातुं शक्यते। मूर्छितवत् इत्यत्र मूर्छित इति मूलः शब्दः, तस्मात् मतुप् प्रत्ययः क्रियते। यथा ह्यस्तनवर्गे अस्माभिः दृष्टं धनवत्, चन्द्रवत्, अनेनैव प्रकारेण मूर्छितवत् इति रूपं भवति। मूर्छितः अस्य अस्ति, मूर्छितः अस्मिन् अस्ति इत्यस्मिन् अर्थे मूर्छित शब्दात् तद् अस्य अस्मिन् अस्ति इति मतुप् प्रत्ययः। प्रक्रियायां मकारस्य वकारादेशः तत्सर्वं ह्यस्तनवर्गे अस्माभिः दृष्टम्। एतत् सर्वं कृत्वा मूर्छितवत् इति शब्दः सिद्ध्यति। मूर्छितः अस्मिन् अस्ति, मूर्छितवान् प्रकोष्ठः इति किमपि वक्तुं शक्यते। अनेन प्रकारेण मूर्छित तथा मूर्छितवत् उभयोः अपि तद्धितप्रत्ययरूपेण साधुत्वं प्रतिपादयितुं शक्यम्। अत्र अस्य सर्वस्य संक्षेपः उक्तः अस्ति। मूर्तः इति तु तद्धितप्रत्ययान्तशब्दः न, अयं तु कृदन्तः शब्दः, तत्र कर्तरि कृत् प्रयोगः अस्ति। मूर्छितवत् इति कृदन्तः शब्दः न, तद्धितान्तः शब्दः, तत्र मतुप् प्रत्ययः अस्ति। The more interesting or the dicey case is the middle one. मूर्छित इति वदामश्चेत् तत्र भावेक्त प्रत्ययः भवितुम् अर्हति, अतः नपुंसकलिङ्गे एव अस्य कृद्वृत्त्या साधुत्वं प्रतिपादयितुं शक्यं। तद्धितवृत्त्या तु मूर्छा अस्य संजाता, तत्र त्रिषु लिङ्गेषु प्रयोगः भवितुम् अर्हति। अतः मूर्छित इति तद्धितवृत्त्या सिद्धः शब्दः तथा च मूर्तः इति कृद्वृत्त्या सिद्धः शब्दः,
एतौ द्वौ शब्दौ भाषायां सामान्यरूपेण प्रयुक्तौ दृश्येते एतयोः अर्थौ अपि समानौ अत एव कोशे अमरकोशे मूर्च्छाले मूर्तमूर्च्छितौ मूर्त तथा मूर्च्छित एतौ शब्दौ समानार्थकरूपेण दत्तौ स्तः अनेन प्रकारेण अस्मिन् पाठे मूर्छित इति शब्दस्य विषये चर्चां कृत्वा तत्र अयं शब्दः तद्धितवृत्त्या सिद्ध्यति इति स्पष्टीकृतमस्ति. So all this middle part, bhave prayogaha, napumsake eva sadhu, and so on is not there in your book, but it is a very interesting aspect. So I took a luxury to add that particular part in this discussion. अनेन प्रकारेण अस्मिन् पाठे मूर्छित इति शब्दस्य साधुत्वं ज्ञापितं वर्तते. अत्रैव भवतां पुस्तके विद्यमानस्य त्रयोविंशत्यधिकशततमस्य पाठस्य अध्ययनं समाप्तं. किञ्च अत्र तद्धितप्रकरणस्य अपि अध्ययनं समाप्तम्. So while teaching this, I got a question. You have a pura taudadika, and if you add an acha pratyaya, technically Buganda Laghupadasya should apply if I'm not mistaken. But I just saw in the book, they just say Nipatanat Pura iti Shabdaha Siddhyati. So just because we want to derive the word Purataha, you do not get Puganda Laghupadasya over here. That's the only explanation. So I just wanted to make sure that I have not made a typing mistake. So I have not made a typing mistake. Your book also says exactly the same thing, Pura plus Acha. And they just don't talk about Upadha Guna. So probably most likely for Nipatana it doesn't happen. That problem doesn't come over here. That's the reason ka pratyay is actually a better solution. That problem doesn't come over here. Pratyay se kitvat tatra upadaha gunaha nishidyate. Ataha ayam prakaraha sarvottama iti tatra Rasagangadhara टीकायाम् उक्तमस्ति. तत्र कश्चन प्रश्नः अस्ति पञ्चम्यर्थे इति एकस्मिन् स्थले अपादानार्थे इति अपरस्मिन् स्थले फॉर ऑल प्रैक्टिकल पर्पसेस इज द सेम परंतु पंचमी विभक्तिः तत्र उपपद पंचमी रूपेण अपि प्रयुज्यते. सो पंचमी विभक्ति इज अ सुपर सेट. इट कैन आइदर बी अ कारक विभक्ति और एन उपपद विभक्ति. सो तत्र अपादाने अर्थे तस्य प्रत्ययः भवति इति उक्तमस्ति चेत् केवलम् अपादाने अर्थे एव उपपद अर्थे न भवति. परन्तु तत्र वार्तिकरूपेण किमुच्यते नो चेत् व्याख्याने किमुच्यते सार्वविभक्तिकः तसि. तो सर्वासु विभक्तिषु अत्र तसि प्रत्ययस्य प्रयोगः भवति इति सामान्यरूपेण उक्तमस्ति एव. So that difference is not to be very specifically or keenly to be looked at in this case. अत्र कश्चन प्रश्नः अस्ति पुरतः इति शब्दस्य रूपसिद्धिः किम् इति प्रश्नः आगच्छति चेत् किं करणीयम्. So you can give all four of them depending on, like, if it is a one line answer you can pick one of them. If it is like 4 line 5 line answer 4 mark question whatever, I don't know the format, but depending on how big the question is you probably need to write all four. If it's just like 1 mark question you can pick one of them and write it. If you just have to pick one of them you can take the last part because your book explicitly says ayam prakaraha sarvottamah iti, so you can pick that up. Murcha shabda is derived using guroshcha halaha. That is correct. Murcha plus a iti guroshcha hala iti sutrena a pratyaya. So murcha plus tap murcha.